गोविंद गोपदे कृष्ण केशवो गणेशप्रजा प्रभो वामनश्चैव नारायणाय श्रीधर पुण्डरीकाक्षो धर्मदेवो सोहरे श्रीनरसिंहो महासिंहो रुद्राकारपुरातनः रमानाथो महीभर्ता भूतलपुरुषोत्तम लोलमित्रप्रियश्चान्तो ब्रह्मादीनामरपुरा पुताना भयनाशनः श्रीरामो रामभद्रस्य भो वन्देकमो गजा भूतावासो गिरावासा श्रीनिवासस्य पुर्य अच्युतानंद गोविंदो विठ्ठल वेंकटनायक धर्मदेवे शरणं धर्मदेवे कदैवतं समस्तदेव कवचं धर्मदेवाधिकारे श्रीमद् वेंकटनाथाय श्रीनिवासाय नमः सहस्राख्य पुरुषा सहस्राख्य सहस्रपाद समोहं विश्वदोत्पाद निष्ठदाम्बुलं पुरुष वेदेन्द्रवम् यद्भूतं गच्छव्यं पताण्डत्येजानः यदन्नीनाथरोहदे एडावानच्च महिमः त्रिपादो गवदे पुरुषः पादोः विश्वानि भूतानि त्रिपादस्यामृतं दिमे यज्ञेन यज्ञवानं देवः दानधर्माः निम्नतमान्याः सन् ते हनाकं यमानसि यत्र पूर्वेः साध्यासन्ति देवाः ॐ यस्तेः मन्यो वीरस्तुत्रदाय नाभोजपुच्छद विश्वामान्तिका काश्यावदा समागन्तगाः विजातहत्रुदे सादा दातहत्रुदा मन्यकेन्द्रोः मन्यरेवाजा देव मन्यर्हो दावरणो जातवेदाः मन्यं विजायण देवानो जेर्याभागिनोः मन्योतमादादोजाः कवेः मन्योतश्रवेः यां पदादाब्जाब्जायस्तु अन्न गं देवाजोः सन्नालो रुद्रेव देवजम्ब एकरत्तम् एकोः बहुमानात्मं विजं वेदं देजादे अकर्तपुस्तकाः इमन्तं भोजम्ब यदिगागमनगे विजयगुरेन्द्रागिमानप्रभोः वस्माकं मन्य हरिभावायः क्रियन्ते नाम मुनिपादयदा अभूत नरोः जातजावत्तदागत्तानं कृत्वाः मन्यो सामेतेहेते जीवानिच्च दुम्बदे कामकृष्णं उपयं धर्मागोतमस्मभ्यं दत्तामृत्समन्यः प्रियंवदाः दाधराः अपरागं वां तस्मादमनबोधवैरबलवन्मादङ्गवानग्रहाः कुम्भोच्चादिवानादिकवडावृत्तेकवत्रागिलाः श्रीवत्सं वीरवाचां मृदुग्रां भागदानागिनोरां प्रत्यस्तत्वानुजातां प्रविणन्दाभाविदानागिरुन्दैः लक्ष्मीवां धनमन्ददाभिरगन्धेवे मद्भागं मन्दसिद्धं गमदगदोमार्दश्यावतारं पादारं पारमित्रं पदनमेवदा पादुरापण्यवं दा वद्यत्त्यप्रचण्डामजनकरोगाप्यरोगावकाश विप्रभ्येमोऽभिजयो विपदनकरां भागदट्यप्रकाण्डे वीरोचार्यां गदाग्रां यमगतमदं वागिदे भूविदद्यात् तद्यात्मज्ञाननेतां यदि परमगितो भूमिपुंसामणिर्मे संसारो तापनित्योपशमनजेहाजाम्बूरा प्रोद्यद्विज्ञानवद्यः यदि मणिकिरणाद्रेणिदम्बोरिजातः रेवत्तां गादिवाचो तिदृतरात्रे मदानन्दतीर्थः चेर्याम्बोधिर्विन्द्यात् वावादनमदं पूर्णे बोधिकेतुः मूर्धन्ये दुन्दरन्ये दुरधर्मिके पच्यते वन्नभाजः चैत्रे धात्रे दुकानं परित्य भूमे वज्धात्रे जुवत्रे
अत्यन्तं नन्दनं परितवदविगेहं दन्तापवाचः अस्माकं भक्तिमेकां भगवतो ते माधवत्या तवायोः तावोष्टां वीरदुप्रां प्रभावगिनमो भोरिभो वृत्यभूते प्राजत्सर्भोरिभूणां ब्रह्मदि मभ्यो वेदिमप्रियभूवे येन विप्रवत्ते ब्रह्मणिप्रभृमत्ताजं रामतेन वेदापवाच इति वयमभ्यो भक्तितो मायुक्युन्न एवं वा वन्दन्त्यं दुरङ्गनारार्धं देवदेयं स्वादन्ते माधुरत्रे सहदादरे जामनित्यारवीडः वैकुण्ठे गण्डरद्धस्तरादुरक्कान्तारण्य लावण्य मूलकान्त कुजारजलवाक्ये सम्बोधितान्द्रः आनन्द वन्दवन्दारदेवता कुन्दवन्दानन्द्य वर्ताम्भो ज्ञानदानां मुरपदमृतो गीतके सुन्दरीणां वृन्देनारण्यमुक्ते दुर्गमगमनागन्द्रदेवेन्द्रसेवे मोकुन्दे मन्दिरे भिन्न रविरथमुदिगन्मोदिनां देवदेव उत्तप्तादित्परत्यट्टगडगडगडसुमानसङ्कट्टमित्या विश्वचूडस्वलिङ्ग प्रकरविकरणक्वादित्मानिनाङ्गा उत्यानं ग्रामिमानः रमदिगदिगदक्षिणगणे वङ्कलेते वृन्दरग्राणां गलेनां रवैरवोज्योषणाविष्कृत्य अस्मिन्नस्मद्गुरूणां कलितरतिरध्यानमङ्गलानां विस्माकं प्राजभूमिं दुत्तरनिगादविगेवप्रबन्धः यस्तोदां चेतास्ते देमोदरबक्ले जगन्मोकवत्सप्राय नन्दं गञ्जत् अवीसतन्नापञ्चगत्येदिगत्य दुःखामां रुक्करक्षो रगरगराकुण्ड विक्रोविदाख्यानामध्यानन्दभूवे सुरमुखगरे भक्त्य परिवेक्षिणाङ्गा भूयाग्नन्मोदविट्टा किमुकुलकलेतज्ञातव्यक्त्या यस्तोदादालं तज्जिन उपदिगदेवत्य कल्पादलोकः मातरमे मातरिष्मं पितरदुलगुरो भ्रातरिष्टाप्रबन्धो स्वामिन्दरवान्दरत्मन् रतरजन्नमुत्यामयानां गोविन्दे देहभक्त्यं पवनितभगवन् लोडिता निरवनित्यामे राजा नित्यल तद्गुणगणप्रदं जाडदे मातुदेव विट्टारचित्तमत्मां विघ्नगुणगणे छत्रवत्तिं गरिष्ठां तं दृष्ट्य ईदराभ्यां मोमुदवरिवारात्मनाजेव केजो यत्कन्दत्ते गुरिञ्जुं सुनेकपारुदृत्येन्द्रपूर्वे स्वाध्यायं दानम्य सुटामवशत वाहिरस्मद्गुरुत्वं तत्त्वज्ञा मुक्तिवाजः सुखे जीवनो योगदातारतम्य दारस्त्रेमिष्टबुद्ध्यं त्रिदेवरणिकपो गोचराणि जपद्धा कामिष्ठां दादिकाके समसुरं दुःखकश्चन्नदाज्ञा विष्णोराज्ञावलित्तं त्रिदिगदन्त्या जाडिदाकरणयाम वन्देऽहं तन्मनोमः गिरिमगिरमहापौरुषो पौरुषाले चादस्य गोवतारः सहित यवो ब्रह्मचर्याणि धर्मेः तस्नेहानां दास्वरगरगरितं निग्रहं देवाच मम्मो मोहापोहयः विडहादिवच भक्तिमत्याभयाने प्रापञ्चां चतुर्हस्त्रै यवगिनं मिदं योजने वरवदन्तं यावत् सञ्जीवनाद्यो सदनिधिपतिकप्राणलङ्कामणेः अद्राक्षे दत्तदन्तं ततवदिगमत्मारयन्दं गत्वा यागं देरागमाङ्ग्रो प्रणतमुदे गच्छने स्वामिलोकः चित्तपश्चादलीलं सुतमसुरं देगोजनानां दौत्या तावद्दित्तारमं च प्रपुलरविवाभद्रपश्चादिगात्र तत्स्वस्थानत्सिकाके द्रेदरदाद्वादं देदनुष्टा केदाङ्ग प्राद्वाभूवद कपेरोपजातेनमुद्गोचराय दुट्टारिपूरः विडितकरहनवदुट्टादिकूटं निष्पेदं नाटकाद्र प्रकटकराद्वादिजन्कोजनो भो एनाजौ रावणारे पीडमणमुदर्पुष्टे तम्बदित्तं किन्निर्ते मेडदित्तः हृदयकोटिब्राह्मणकातः देवादेव्यप्रणेते श्रवणकरामजोभिनाथ या देवो यत्रियातः दहाभुजं करोद्रामनामः वृन्दः दृष्ट्वा वे बालवेष्टे करोद्रं पुरिपदिन्नचिदन्नं धन्मं भूय प्रणतिपिता Thank you.
गुणगणलिया जीवजाञ्जालिविद्या तज्जत्वे संसारे गजवेगमरे राजोदेष्ट ब्रह्माणं निर्गुणोऽहम् ओम यज्ञेनाश्रवणं पदे बहादानि धर्माणि प्रथमान्याः सन् ते हरागं मघ्यमानश्यत्र पूर्वे राज्यासन्ति देवाः श्रीवत्तस्य वायुसमारोहो जमावेदाप्तो मांजे दानं धनं भवतलापं सा संवत्सरं दीर्घमायुः दीर्घमायुष्ये शान्ति